ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवतम श्रीमद्भागवतम प्रथम स्कंदः अथ अथ प्रथमो ध्यायः। हरिश्री गणपतये नमः। जन्माद्यस्य यतोऽन्वयात् इतरत चार्थेष्वभिज्ञ स्वराड् तेने ब्रह्म हृदाय आदिकवये मुह्यन्ति यत् सूरयः तेजोवारि मृधां यथा विनिमयो यत्र त्रिसर्गो अमृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्म प्रोञ्चित कैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्र योन्मूलनं श्रीमद् भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्य वरुद्य तेत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् निगम कल्प तरोर्गलितं फलम् शुक मुखाद् अमृत द्रव संयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः नैमिषे अनिमिष क्षेत्रे ऋषय शौनकादयः सत्रं स्वर्गाय लोकाय सहस्र सममासत त एकदा तु मुनयः प्रातर् हुद हुदाग्नयः सत्कृतं सूतं आसीनं पप्र चूरिदं आदरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि दीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः
अन्ये अन्ये च च मुनयः मुनयः सूत सूत परावरविदो द विदुः विदुः वेत्थ वेत्त त्वं त्वं सौम्य सौम्य तत् तत् सर्वं सर्वं तत्त्वतस्त तत्त्वतस्त अनुग्रहात् अनुग्रहात् भ्रूयु ब्रूयु स्निग्धस्य स्निग्धस्य शिष्यस्य शिष्यस्य गुरवो गुरवो गुह्यम् गुह्यम् अप्युत अप्युत तत्र तत्र तत्राञ्जसा तत्राञ्जसा आयुष्मन् आयुष्मन् भवता भवता यद्दुवि यद्वि विनिश्चितं विनिश्चितं पुंसामेकान्ततः पुंसाम् एकन्ततः श्रेयस् श्रेयस् तन्न तन्न शंसितुम् संस्कृतम् अर्हसि अर्हसि प्रायेणाल् प्राणेयान् अल्पायुष्यस्तभ्य अल्पायुष्यः सभ्य कलावस्मिन् कलावस्मिन् युगे युगे जनाः जनाः मन्दासु मन्दासु मन्द मन्द मतयो मतयो मन्दभाग्या मन्दभाग्या ह्युपद्रुताः प्रबुद्धृताः भूरिणि भूरिणि भूरि भूरि कर्माणि कर्माणि श्रोतव्यानि श्रोतव्यानि विभागशः विभागशः अत अत साथोत्र सादोत्र यत् यत् सारं सारं समुद्धृत्य समुद्धृत्य मनीषया मनुष्य ब्रूहिण ब्रूहिण श्रद्दधानानां श्रद्धानानां येनात्मा येनात्मा सम्प्रसीदति सम्प्रसीदति सूत सूत जानासि जानासि भद्रं भद्रं ते ते भगवान् भगवान् सात्वतां सात्वतां पतिः पतिः देवक्यां देवक्यां वसुदेवस्य वसुदेवस्य जातो जातो यस्य यस्य चिकीर्षया चिकीर्षया तन्न तन्न शुश्रूष शुश्रूष आणानाम् आनानाम् अहस्य अहस्य गानु कानु वर्णितुम् वर्णितुं यस्यावतारो यस्यावतारो भूतानां भूतानां क्षेमाय क्षेमाय च च भवाय च च आपन् आपन् संसृतिं संस्कृतिं घोरां घोरां यन्नाम यन्नाम विवशो विवशो गृणन् गृणन् ततः सद्यो ततः सद्य विमुच्येद विमुच्येत यद्भिभेति यद्बिभेति स्वयं स्वयं भयं भयं यत्पाद यत्पाद संश्रयाः संशयाः सूत सूत मुनय मुनय प्रशमायनाः प्रशलायनाः सद्य सद्य पुनन्त्युपस्पृष्टाः पुनर्दृशपुस्तब्धाः पुनन्ति पुनन्ति उपस्पृष्टाः उपसृष्टाः सर्धुन्याप स्वर्धुन्यापो अनुसेवया अनुसेवय को वा को वा भगवत् भगवत् तस्य तस्य पुण्यश्लोकेड्य पुण्यश्लोकेद्य कर्मणः कर्मणः शुद्धिकामो शुद्धिकामो न शृणुयात् न शृणुयात् यश यश कलिमलापकम् कानिमपाहं कलिम् फलम् अलापकम् अलापहं तस्य तस्य कर्माणि कर्माणि उदाराणि उदाराणि परिगीतानि परिगीतानि सूरिभिः सूरिभिः ब्रूहि ब्रूहि न न श्रद्दधानानां श्रद्धानानां लीलया लीलया
दधत ततत कलाः कलाः अधाख्याहि अदाख्याहि हरेर्धीमन् हरिर्धीमन् अवतार अवतार कथा कथा शुभाः शुभाः लीला लीला विदधत विदधत स्वैरम् स्वैरम् ईश्वरस्यात् ईश्वरस्यात् आत्ममायया आत्ममायया वयं तु वयं तु न न विदृप्याम वितृप्याम उत्तम उत्तम श्लोक श्लोक विक्रमे विक्रमे यत् यत् शृण्वतां शृण्वतां रसज्ञानां रसज्ञानां स्वादु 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 पदे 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 कृतवान् कृतवान् किल किल वीर्याणि वीर्याणि सह सह रामेण रामेण केशवः केशवः अतिमर्त्यानि अतिमत्यानि भगवान् भगवान् गूढ गूढ कपटम् कपटम् आनुषः आनुषः कलिम् कलिम् आगतम् आगतम् आज्ञाय आज्ञाय क्षेत्रेऽस्मिन् क्षेत्रेऽस्मिन् वैष्णवे वैष्णवे वयम् वयम् आसीना आसीना दीर्घसत्रेण दीर्घसत्रेण कथायां कथायां सक्षणा सक्षणा हरे हरे त्वं त्वं न सन्दर्शितो न सन्दर्शितो दात्रा दात्रा दुस्तरं दुस्तरं निस्ति न्यस्ति तीर्षतां तीर्षतां कलिं कलिं सत्त्वकरं सत्त्वहरं पुंसां पुंसां कर्णधार कर्णधार इवार्णवम् एवार्णवम् ब्रूहि ब्रूहि योगेश्वरे योगेश्वरे कृष्णे कृष्णे ब्रह्मण्ये ब्रह्मण्ये धर्मवर्मणि धर्मवर्मणि स्वां स्वां काष्ठाम् काष्ठाम् अधुनोपेदे अदनोपेदे धर्म धर्म कं कं शरणं शरणं गतः गतः इति इति श्रीमद्भागवते श्रीमद्भागवते महापुराणे महापुराणे पारमहंस्यां पारमहंस्यां संहितायां संहितायां प्रथमस्कन्धे प्रथमस्कन्धे नैमिषीयोपाख्याने नैमिषीमप्यामे नैमिषीय नैमिषीय उपाख्याने उपाख्याने प्रथम प्रथम अध्यायः अध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।